अथ श्रीललितात्रिशतीस्तोत्रम्। अस्य श्रीललितात्रिशतिस्तोत्रमहामन्त्रस्य भगवान् हयग्रीवऋषिः, अनुष्टुप्छन्दः, श्रीललितामहात्रिपुरसुन्दरी देवता, ऐं बीजं, सौं शक्तिः, क्लीं कीलकं। श्रीललितात्रिपुरसुन्दरी प्रसादसिद्ध्यर्थे जपे विनियोगः। ध्यानम् अतिमधुरचापहस्ताम् अपरिमितामोदबाणसौभाग्याम् अरुणामतिशयकरुणाम् अभिनवकुलसुन्दरीं वन्दे। ॐ श्रीहयग्रीव उवाच। ककाररूपा कल्याणी कल्याणगुणशालिनी कल्याणशैलनिलया कमनीया कलावती कमलाक्षी कल्मषघ्नी करुणामृतसागरा कदम्बकाननावासा कदम्बकुसुमप्रिया कन्दर्पविद्या कन्दर्पजनकापाङ्गवीक्षणा कर्पूरवीटिसौरभ्यकल्लोलितककुप्तटा कलिदोषहरा कञ्जलोचना कम्रविग्रहा कर्मादिसाक्षिणी कारयित्री कर्मफलप्रदा एकाररूपा चैकाक्षर एकानेकाक्षराकृतिः एतत्तदित्यनिर्देश्या चैकानन्दचिदाकृतिः एवमित्यागमाबोध्या चैकभक्तिमदर्चिता एकाग्रचित्तनिर्ध्याता चैषणारहिता धृता एला सुगन्धिचिकुरा चैनः कूटविनाशिनी एकभोगा चैकरसा चैकैश्वर्यप्रदायिनी एकातपत्रसाम्राज्यप्रदा चैकान्तपूजिता एधमानप्रभा चैजदनेकजगदीश्वरी एकवीरादिसंसेव्या चैकप्राभवशालिनी ईकाररूपा चेशित्री चेप्सितार्थप्रदायिनी ईदृगित्यविनिर्देश्या चेश्वरत्वविधायिनी ईशानादिब्रह्ममयी चेशित्वाद्यष्टसिद्धिदा ईक्षित्रीक्षणसृष्टाण्ड कोटिरीश्वरवल्लभा ईडिता चेश्वरार्धाङ्ग शरीरेशाधिदेवता ईश्वरप्रेरणकरी चेशताण्डवसाक्षिणी ईश्वरोत्सङ्गनिलया चेति बाधाविनाशिनी ईहा विरहिता चेशशक्तिरीषत्स्मितानना लकाररूपा ललिता लक्ष्मीवाणी निषेविता लाकिनी ललनारूपा लसदाडिमपाटला ललन्ती कालसत्फाला ललाटनयनार्चिता लक्षणोज्ज्वलदिव्याङ्गी लक्षकोट्याण्डनायिका लक्ष्यार्था लक्षणागम्या लब्धकामा लतातनुः ललामराजदलिका लम्बी मुक्ता लताञ्चिता लम्बोदरप्रसूर्लभ्या लज्जाढ्या लयवर्जिता ह्रीङ्काररूपा ह्रीङ्कारनिलया ह्रीं पदप्रिया ह्रीङ्कारबीजा ह्रीङ्कारमन्त्रा ह्रीङ्कारलक्षणा ह्रीङ्कारजपसुप्रीता ह्रीमती ह्रीं विभूषणा ह्रीं शीला ह्रीं पदाराध्या ह्रीं गर्भा ह्रीं पदाभिधा ह्रीङ्कारवाच्या ह्रीङ्कारपूज्या ह्रीङ्कारपीठिका ह्रीङ्कारवेद्या ह्रीङ्कारचिन्त्या ह्रीं ह्रीं शरीरिणी हकाररूपा हलधृक् पूजिता हरिणेक्षणा हरप्रिया हराराध्या हरिब्रह्मेन्द्रवन्दिता हयारूढा सेविताङ्घ्रिः हयमेधसमर्चिता हर्यक्षवाहना हंसवाहना हतदानवा। हत्यादिपापशमनी हरिदश्वादिसेविता हस्तिकुम्भोत्तुङ्गकुचा हस्तिकृत्तिप्रियाङ्गना। हरिद्राकुङ्कुमादिग्धा हर्यश्वाद्यमरार्चिता हरिकेशसखीहादि विद्याहालामदालसा। सकाररूपा सर्वज्ञा सर्वेशी सर्वमङ्गला सर्वकर्त्री सर्वभर्त्री सर्वहन्त्री सनातना। सर्वानवद्या सर्वाङ्गसुन्दरी सर्वसाक्षिणी सर्वात्मिका सर्वसौख्यदात्री सर्वविमोहिनी। सर्वाधारा सर्वगता सर्वावगुणवर्जिता सर्वारुणा सर्वमाता सर्वभूषणभूषिता। ककारार्था कालहन्त्री कामेशी कामितार्थदा कामसञ्जीवनी कल्या कठिनस्तनमण्डला। करबोरुः कलानाथमुखी कचजिताम्बुदा कटाक्षस्यन्दिकरुणा कपाली प्राणनायिका। कारुण्यविग्रहा कान्ता कान्तिधूतजपावलिः कलालापा कम्बुकण्ठी करनिर्जितपल्लवा। कल्पवल्ली समभुजा कस्तूरी तिलकाञ्चिता हकारार्था हंसगतिः हाटकाभरणोज्ज्वला। हारहारी कुचाभोगा हाकिनी हल्यवर्जिता हरित्पतिसमाराध्या हठात्कारहतासुरा। हर्षप्रदा हविर्भोक्त्री हार्दसन्तमसापहा हल्लीसलास्य सन्तुष्टा हंसमन्त्रार्थरूपिणी। हानोपादाननिर्मुक्ता हर्षिणी हरिसोदरी हाहाहूहू मुखस्तुत्या हानिवृद्धिविवर्जिता। हय्यङ्गवीणहृदया हरिगोपारुणांशुका लकाराख्या लतापूज्या लयस्थित्युद्भवेश्वरी। लास्यदर्शनसन्तुष्टा लाभालाभविवर्जिता लङ्घेतराज्ञा लावण्य शालिनी लघुसिद्धिदा। लाक्षारससवर्णाभा लक्ष्मणाग्रजपूजिता लभ्येतरा लब्धभक्ति सुलभा लाङ्गलायुधा। लग्नचामरहस्तश्री शारदा परिवीजिता लज्जापदसमाराध्या लम्पटा लकुलेश्वरी। लब्धमाना लब्धरसा लब्धसम्पत्समुन्नतिः ह्रींकारिणी ह्रींकाराद्या ह्रीमध्या ह्रीं शिखामणिः। ह्रींकारकुण्डाग्निशिखा ह्रींकारशशिचन्द्रिका ह्रींकारभास्कररुचिः ह्रींकारबोधचञ्चला। ह्रींकारकन्दाङ्कुरिका ह्रींकारैकपरायणा ह्रींकारदीर्घिका हंसी ह्रींकारोद्यानकेकिनी। ह्रींकारारण्यहरिणी ह्रींकारावालवल्लरी ह्रींकारपञ्जरशुखी ह्रींकाराङ्गणदीपिका। ह्रींकारकन्दरासिंही ह्रींकाराम्भोजभृङ्गिका ह्रींकारसुमनो माध्वी ह्रींकारतरुमञ्जरी। सकाराख्या समरसा सकलागमसंस्तुता सर्ववेदान्ततात्पर्य भूमिः सदसदाश्रया। सकला सच्चिदानन्दा साध्या सद्गतिदायिनी सनकादिमुनिध्येया सदाशिवकुटुम्बिनी। सकालाधिष्ठानरूपा सत्यरूपा समाकृतिः सर्वप्रपञ्चनिर्मात्री समनाधिकवर्जिता। सर्वोत्तुङ्गा सङ्गहीना सगुणा सकलेष्टदा ककारिणी काव्यलोला कामेश्वरमनोहरा। कामेश्वरप्राणनाडी कामेशोत्सङ्गवासिनी कामेश्वरालिङ्गिताङ्गी कामेश्वरसुखप्रदा। कामेश्वरप्रणयिनी कामेश्वरविलासिनी कामेश्वरतपःसिद्धिः कामेश्वरमनःप्रिया। कामेश्वरप्राणनाथा कामेश्वरविमोहिनी कामेश्वरब्रह्मविद्या कामेश्वरगृहेश्वरी कामेश्वराह्लादकरी कामेश्वरमहेश्वरी कामेश्वरी कामकोटि निलया काङ्क्षितार्थदा लकारिणी लब्धरूपा लब्धधीर्लब्धवाञ्छिता लब्धपापमनोदूरा लब्धाहङ्कारदुर्गमा लब्धशक्तिर्लब्धदेहा लब्धैश्वर्यसमुन्नतिः लब्धवृद्धिर्लब्धलीला लब्धयौवनशालिनी लब्धातिशय सर्वाङ्ग सौन्दर्या लब्धविभ्रमा लब्धरागा लब्धपतिः लब्धनानागमस्थितिः लब्धभोगा लब्धसुखा लब्धहर्षाभिपूरिता ह्रीङ्कारमूर्तिर्ह्रीङ्कार सौधशृङ्गकपोतिका ह्रीङ्कारदुग्धाब्धिसुधा ह्रीङ्कारकमलेन्दिरा ह्रीङ्कारमणिदीपार्चिः ह्रीङ्कारतरुशारिका ह्रीङ्कारपेटकमणिः ह्रीङ्कारादर्शबिम्बिता ह्रीङ्कारकोशाशिलता ह्रीङ्कारास्थाननर्तकी ह्रीङ्कारशुक्तिकामुक्ता मणिर्ह्रीङ्कारबोधिता ह्रीङ्कारमयसौवर्णस्तम्भविद्रुमपुत्रिका ह्रीङ्कारवेदोपनिषद् ह्रीङ्कारध्वरदक्षिणा ह्रीङ्कारनन्दना राम नवकल्पकवल्लरी ह्रीङ्कारहिमवद्गङ्गा ह्रीङ्कारार्णवकौस्तुभा ह्रीङ्कारमन्त्रसर्वस्वा ह्रीङ्कारपरसौख्यदा। इति श्रीललितात्रिशक्तिस्तोत्रं सम्पूर्णम्।